ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಮಂಗಳವಾರದ ಷಷ್ಠಿ. ಈ ದಿನದಂದು ಆಯುಷ್ಮಾನ್ ಯೋಗ ಮತ್ತು ಪ್ರೀತಿ ಯೋಗಗಳು ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ನಮಗೆ ಗೊತ್ತಿರುವ ಹಾಗೆ ಮಂಗಳವಾರದ ದಿನವು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ದಿನ ಮತ್ತು ಷಷ್ಠಿ ತಿಥಿಯು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಪ್ರಿಯ ತಿಥಿ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ 5 ಸಹಸ್ರ, ಅಂದರೆ 5000 ಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಸಿಗ್ತದೆ. ಇಷ್ಟಪಟ್ಟ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ. ಮಾನಸಿಕ ಮತ್ತು ಶಾರೀರಿಕ ಬಲ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಸರಿಯಾದ ನಿರ್ಧಾರ ತೆಗೆದುಕೊಳ್ಳುವ ಪ್ರಜ್ಞೆ ಬರುತ್ತದೆ. ಜೀವನ ಪಾವನವಾಗುತ್ತದೆ. ಯಾವುದೇ ರೀತಿಯ ಸರ್ಪ ಅಥವಾ ನಾಗದೋಷವಿದ್ದರೂ ಅದು ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಪಾಪ ಹಾಗೂ ದೋಷ ರಾಶಿ ಪರಿಹಾರವಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಮನಸಾದೇವಿಯ ತಾಯಿ ಯಾರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಪಾರ್ವತಿ ತಾಯಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮಂಜುಳಾ ಎಸ್. ಮಂಜುಳಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರ್ಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಕುಕ್ಕೆ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವಾಲಯ ಯಾವ ರಾಜ್ಯದಲ್ಲಿದೆ? ಎ ಆಂಧ್ರ ಪ್ರದೇಶ, ಬಿ ಉತ್ತರ ಪ್ರದೇಶ, ಸಿ ಕರ್ನಾಟಕ, ಡಿ ತಮಿಳುನಾಡು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂಗಳವಾರದ ಷಷ್ಠಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्युतेन्द्रपद्मसम्भवाधिपं शिष्टलोकचिन्तितार्थसिद्धदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम्। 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 आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्युतेन्द्रपद्मसम्भवाधिपं। शिष्टलोकचिन्तितार्थसिद्धदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम्। आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्युतेन्द्रपद्मसम्भवाधिपं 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 शिष्टलोकचिन्तितार्थसिद्धदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम्। आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्युतेन्द्रपद्मसम्भवाधिपं। शिष्टलोकचिन्तितार्थसिद्धदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम्। आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्युतेन्द्रपद्मसम्भवाधिपं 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 शिष्टलोकचिन्तितार्थसिद्धदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम्। आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्युतेन्द्रपद्मसम्भवाधिपं। शिष्टलोकचिन्तितार्थसिद्धदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम्। आश्रिताखिलेष्टलोकरक्षणामराङ्घ्रिपं शक्तिपाणिमच्युतेन्द्रपद्मसम्भवाधिपं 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 शिष्टलोकचिन्तितार्थसिद्धदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम्।